नमः मम नाम विश्वासः अद्य गीतमेकं श्रावितुमिच्छामि गीतस्य रचयिता श्री GSS मूर्तिवर्यः एतद् गीतं मह्यं किमर्थम् अरोचत इति पृष्टे उत्तरं तु एतत् अहं सङ्गणकाभियान्त्रिकोऽस्मि गूगल् इति कार्यालयस्य सेवायां रतः अस्य कार्यालयस्य उपलब्धीनां च कीलकानां महती प्रशंसा क्रियते श्रीमता मूर्तिना तथा च अनुष्टुप् छन्दसि बहु सम्यक् रूपेण तेन विरचितम् इदं गीतम् अतः मह्यं संस्कृतप्रियाय पद्यरचनाकलाभिमानिने तथा गूगल् कर्मचारिणे बहु रोचते अस्तु विलम्बेन आलम् इदं गीतं भवद्भ्यः श्रावयामि गूगलगीता इति कुत्र किं क्रियते वस्तु कुत्र विक्रियते च तत् किं मूल्यं च भवेन्मित्र गूगलं शरणं व्रज अस्वस्थमद्यमेपत्यं गूगलः किं च भेषजं कुत्रास्ति वैद्यः मे ब्रूहि गूगलं शरणं व्रज भोजनाय क्व गच्छाम किं खाद्यं तत्र लभ्यते किं मूल्यं च कियत्तूरं गूगलं शरणं व्रज चलच्चित्रालयं कुत्र तत्र किं चित्रदर्शनं तत्र दर्शनवेला का गूगलं शरणं व्रज कुत्रास्म्यहमिदानीं भोः कियत्तूरं हि मद्गृहं वर्त्मना केन गच्छानि गूगलं शरणं व्रज विश्रान्त्यै कुत्र गच्छाम तत्रासीदाम वा कथं तत्र पश्याम किं मित्र गूगलं शरणं व्रज कोऽर्थपदस्य तत्वाक्ये कथं सम्यक् प्रयुज्यते समानार्थपदं किं स्यात् गूगलं शरणं व्रज चित्राणि द्रष्टुमिच्छामि श्रोतुमिच्छामि गायनम् इच्छामि पठितुं ग्रन्थं गूगलं शरणं व्रज शालायां सहपाठी मे कुत्राद्येति कुतूहलं देशकालततायामं गूगलं शरणं व्रज चेतुमिच्छसि किं पत्नीं पतिं जामातरं स्नुषां नवोद्योगं तदा सद्यः गूगलं शरणं व्रज विमानरेल्यानानां गमनागमनेषु किं विलम्बं सूच्यते मित्र गूगलं शरणं व्रज कुत्र वर्षति पर्जन्यः कुत्र शैत्यं कियन्मितं कुत्र सूर्यप्रखरता गूगलं शरणं व्रज नगरे मम का वार्ता मत्तेषे वा महीतले क्रीडासु जनसौख्ये च गूगलं शरणं व्रज तत्त्वार्थशास्त्रविज्ञान गणिताध्ययने स्पृहा सर्वज्ञानमहाद्वारं गूगलं शरणं व्रज आत्मानन्दं मनःशान्तिं तृप्तिं वाञ्छसि वा यदि गूगलं सम्परित्यज्य श्रीहरिं शरणं व्रज एवं कविना मूर्तिवर्येण बहु सम्यग्रीत्या गूगल् संस्थायाः कार्यस्य स्तुतिः कृता गूगल् संस्थायाः ध्येयः तु महाध्येयस्तु एवमस्ति आर्गनैज् द वर्ल्ड्स् इन्फर्मेशन् इति आर्गनैज् द वर्ल्ड्स् इन्फर्मेशन् एवं तेन अन्वेषणसौलभ्यं तया संस्थया अन्वेषणसौलभ्यं बहु सुष्ठुरूपेण समुपलब्धं कारितम् एवम् एतत् पद्यपठनं भवद्भ्यः अरोचत इति मन्यमानोऽहम् अत्र विरमामि धन्योऽस्मि शुभसन्ध्या भवद्भ्यः